संभावना स्यादुत्प्रेक्षा वस्तुहेतु फलात्मना इति वर्तते। उक्तानुक्तास्पदाद्यात्र सिद्धा असिद्धास्पदे परे। ओके, गॉट इट बीवीजी? एतत् कुत्र अस्ति आचार्य? उत्प्रेक्षालङ्कारः पेज नंबर 44। yeah. पठतु पठतु। उत्प्रेक्षालङ्कारः संभावना स्याद् उत्प्रेक्षा वस्तुहेतुफलात्मना उक्तानुक्तास्पदाद्यात्र सिद्धा सिद्धास्पदे परे। तत्र पदच्छेदः कथं? संभावना स्यात् उत्प्रेक्षा संभावना उत्प्रेक्षा स्यात् वस्तु हेतु फलात्मना। वस्तुत्प्रेक्षा हेतुत्प्रेक्षा फलोत्प्रेक्षा इति उत्प्रेक्षायां त्रैविध्यम्। ओके, अनन्तरम् उक्तानुक्तास्पदाद्यात्र अत्र पदच्छेदः कथम्? उक्तानुक्तास्पदा आद्या। ओके, उक्तानुक्तास्पदा आद्या अत्र। उक्तानुक्तास्पदा आद्या अत्र सिद्धा सिद्धास्पद स्पदे परे। आस्पदा आस्पदे आस्पदाः रमा रमे रमाः तद्वत् शब्दः। एवञ्च यत्र संभावना क्रियते तत्र उत्प्रेक्षालङ्कारः। संभावना नाम किम् इति मया उक्तं। निश्चय भिन्नं सन्देह भिन्नं च ज्ञानं संभावना भवति। निश्चयोपि न भवति, संशयोपि नास्ति। संशयात् किञ्चित् उत्कृष्टं ज्ञानं भवति, निश्चयात् किञ्चित् अपकृष्टं ज्ञानं यद्भवति तदेव ज्ञानं संभावना इत्युच्यते। अतः एवमुच्यते उत्कट एकतरकोटिकः संशयः संभावना इति लक्षणं। संभावनायाः लक्षणं किम्? उत्कट एकतरकोटिकः संशयः संभावना इति। संशयमध्ये किं भवति? कोटिद्वयं भवति। अस्माभिः कोटि इति उच्यते। कोटिद्वयं नाम किं? विभागद्वयं भवति। किं भवति? विभागद्वयं भवति। दूरस्थ ऊर्ध्वपुरुषं दृष्ट्वा किम् अयं पुरुषः न वा, पुरुषः न वा इति विभागद्वयं भवति। तत्र एकस्मिन् विभागे 50% भवति, अपरस्मिन् विभागे 50% भवति। ज्ञातं वा? अतः संशयमध्ये साक्षात् उभयकोटिषु मध्ये उभयकोट्योः पुनः तत्र समानरूपेण ज्ञानं भवति। परन्तु संभावना विषये पुनः तत्र उत्कट एकतरकोटिकः संशयः संभावना। कोटिः अत्र उत्कटा भवति इति उच्यते। किञ्चित् उत्कटा भवति। कथं? दूरात् यदि ऊर्ध्वव्यक्तिं यदि पश्यामः तर्हि प्रायः अयं पुरुषः इति मन्ये इति यदि उच्यते, प्रायः अयं पुरुषः अथवा पुरुष इति मन्ये इति यदि उच्यते तर्हि संभावना भवति। तत्र पुरुष अभावविषये पुरुष अभावकोटिकः न्यूनः भवति। प्रायः पुरुषः इति कथनेन पुरुषविषये किञ्चित् आधिक्यं भवति ज्ञाने। अतः उत्कट एकतरकोटिकः संशयः संभावना इति केचित्। अतः तत् संशयः एव वर्तते अत्रापि। तत्र विभागद्वयं वर्तते, परन्तु एकस्मिन् विभागे ज्ञानविषयपदार्थः अधिकरूपेण भासते। अतः तत्र संभावना इत्युच्यते। अन्यधर्मसम्बन्धनिमित्तेन अन्यस्य अन्यतादात्म्यसंभावनम् उत्प्रेक्षा इति निष्कर्षः। एवं कुतः क्रियते संभावना? क्रियते
संभावनायाः कारणं किम् इति चेत् एतदुच्यते अन्यधर्मसम्बन्धेन निमित्तेन अन्यस्य अन्यतादात्म्यसम्भावनम् पूर्णरूपेण अन्यतादात्म्यम् अत्र न उच्यते यदि पूर्णरूपेण अन्यतादात्म्यम् उच्यते अर्थात् अभेदः यदि उच्यते तर्हि रूपकालङ्कारः भवति मुखं मुखं किं मुखं चन्द्रः अत्र किं भवति मुखं चन्द्रः इति निश्चयेन अस्माभिः उच्यते अतः अत्र किं भवति मुखं चन्द्रः इति कथनेन अत्र रूपकालङ्कारः भवति कुतः मुखे चन्द्र अभेदः दृश्यते इदानीम् अस्माभिः किम् उच्यते मुखं चन्द्र इति मन्ये ओके मुखं प्रायः चन्द्रः अथवा मुखं चन्द्र इति मन्ये इति उच्यते एवं यदि कथ्यते चन्द्र इति मन्ये इति यदि कथ्यते तर्हि मुखे चन्द्रत्वम् आरोप्यते चन्द्रतादात्म्यसम्भावना वर्तते पूर्णरूपेण चन्द्रतादात्म्यं न उक्तं चन्द्र इति मन्ये इत्येव अस्माकं वाक्यं वर्तते अतः पूर्णरूपेण चन्द्रात् अभेदः मुखे न भासते संभावना भवति अतः अन्यधर्मसम्बन्धेन निमित्त एवं कुतः उच्यते मुखं दृष्ट्वा चन्द्र इति मन्ये इति कुतः उक्तम् इति चेत् चन्द्रे यः धर्मः वर्तते सः धर्मः मुखेऽपि वर्तते चन्द्रे कः धर्मः वर्तते चन्द्रे आह्लादकत्वरूपो धर्मः वर्तते संतोषजनकत्वरूपो धर्मः वर्तते अतः चन्द्रगतधर्मः शिशोः मुखे वर्तते मुखं दृष्ट्वा किं जायते तमालं दृष्ट्वा किं जायते तव आनन्दः जायते अतः आह्लादकत्वं शिशोः मुखे वर्तते चन्द्रेऽपि तद् आह्लादकत्वं वर्तते अतः किमुच्यते मुखं चन्द्र इति मन्ये इति यदि उच्यते तर्हि किम् उत्प्रेक्षालङ्कारः संभावना एतावत् सर्वम् उच्यते इदानीं पश्यतु मुखं चन्द्र इव सुन्दरं किं वदतु मुखं चन्द्र इव सुन्दरम् इति यदि उच्यते तर्हि उपमालङ्कारः ज्ञातं वा अनन्तरं अनन्वयालङ्कारः अनन्वयालङ्कारे कथं भवति मुखं मुखमिव सुन्दरं वदतु यदि मुखं मुखमिव सुन्दरं सुन्दरम् इति यदि उच्यते तर्हि अनन्वयालङ्कारः उपमेयोपमालङ्कारः कथं मुखं चन्द्रः इव सुन्दरं चन्द्रः मुखमिव सुन्दरः इति यदि उच्यते तर्हि उपमेयोपमालङ्कारः अनन्तरं प्रतीपालङ्कारः भवति प्रतीपालङ्कारे कथं भवति चन्द्रः मुखम् इव सुन्दरः इति प्रतीपालङ्कारः विरुद्धरूपेण उच्यते यत् लोके यत् उपमानत्वेन यत् प्रसिद्धं वर्तते तस्य उपमेयत्वकल्पनम् उपमेयत्वेन यस्य प्रसिद्धिर्वर्तते तस्य उपमानत्वप्रकल्पनं यदि क्रियते तर्हि प्रतीपालङ्कारः अतः कथम् उच्यते चन्द्रः मुखम् इव सुन्दरः इति यदि उच्यते तर्हि प्रतीपालङ्कारः भवति अनन्तरं रूपकालङ्कारः मुखं चन्द्रः मुखं साक्षात् चन्द्रः इति यदि उच्यते तर्हि अभेदरूपकालङ्कारः तादृप्यरूपकालङ्कारः कथं भवति मुखं
अपरः चन्द्रः मुखम् अपरः चन्द्रः इति यदि उच्यते तर्हि तादृप्यरूपकालङ्कारः अनन्तरम् अनन्तरं किं वर्तते रूप अपन्नति अलङ्कारः एवं किल नैव अनन्तरं उल्लेखालङ्कारः परिणामालङ्कारः परिणामालङ्कारे कथं वक्तव्यं परिणामालङ्कारे परिणामः क्रियार्थश्चेत् विषयी विषयात्मना इति वर्तते अतः अत्र मुखब्जेन मुखाब्जेन अथवा मुखकमलेन इति उच्यते मुखकमलेन मुखकमलेन वीक्षते मुखकमलेन सः वीक्षते रामः मुखकमलेन सीतां पश्यति सीतामुखं पश्यति इति यदि उच्यते तर्हि अत्र परिणामालङ्कारः परिणामक्रियार्थश्चेत् विषय अनन्तरम् उल्लेखालङ्कारः कथं भवति इति चेत् मुखं दृष्ट्वा इदं श्रीकृष्णस्य मुखं मुखमेव दृष्ट्वा बहुधा उल्लेखनं भवेत् उल्लेखालङ्कारे मुखं दृष्ट्वा इदं साक्षात् चन्द्र इति कमलमिति अनन्तरं चन्द्रः इति कमलमिति अनन्तरं मुखं प्रति किम् उच्यते अन्यत् सर्वं मुखं दृष्ट्वा इति यदि बहुधा उल्लेखः क्रियते तर्हि उल्लेखालङ्कारः तत्र एकमेव मुखं वर्तते मुखं दृष्ट्वा बहुभिः बहुधा उल्लेखः क्रियते अतः तर्हि उल्लेखालङ्कारो भवति अनन्तरं स्मृतिभ्रान्तिसन्देहालङ्कारः स्मृत्यलङ्कारः कथं भवति मुखं रामस्य मुखं दृष्ट्वा कमलं दृष्ट्वा अहम् अथवा चन्द्रं दृष्ट्वा अहं रामस्य मुखं स्मरामि पूर्णचन्द्र पूर्णिमायाम् अद्य पूर्णिमा किल पूर्णिमायां पूर्णिमाचन्द्रं दृष्ट्वा अहं रामस्य मुखं स्मरामि इति यदि उच्यते तर्हि स्मृत्यलङ्कारः भ्रान्त्यलङ्कारः कदा भवति साक्षात् मुखं दृष्ट्वा सः रामस्य मुखं दृष्ट्वा इदं लक्ष्मणस्य मुखं वर्तते इति यदि उच्यते तर्हि भ्रान्तिमदलङ्कारः रामस्य मुखं दृष्ट्वा अथवा कृष्णस्य मुखं दृष्ट्वा इदं श्रीकृष्णस्य मुखम् उत बलरामस्य मुखम् इति यद्युच्यते तर्हि सन्देहालङ्कारः एवञ्च स्मृति भ्रान्ति सन्देहालङ्कारः अनन्तरम् अपन्नुतिरलङ्कारः कथं भवति मुखं दृष्ट्वा हे नेदं रामस्य मुखं गङ्गानद्यां समुत्पन्नं कमलम् इदं नेदं मुखं किन्तु सुन्दरं सुवर्णं कमलम् इति यद्युच्यते तर्हि अपन्नुतिरलङ्कारः शुद्धापन्नुतिः अलङ्कारः अपन्नुति अलङ्कारे बहु प्रभेदाः सन्ति परन्तु तन्मास्तु इदानीम् अनन्तरम् अपन्नुति अलङ्कारानन्तरं किं भवति उत्प्रेक्ष्य अलङ्कारः भवति रामस्य मुखं दृष्ट्वा किमुच्यते प्रायः रामस्य इदं मुखम् अथवा
अहम इदं रामस्य मुखम् इति मन्ये इति यदि उच्यते तर्हि संभावना कृता। अतः अत्र किमुच्यते अस्माभिः उत्प्रेक्षालङ्कारः। आचार्य न श्रूयते। स्वरूपोत्प्रेक्षा इत्यर्थम्। वस्तुनः कस्यचित् वस्तुन्तरात्म तादात्म्य संभावना वस्तुत्प्रेक्षा। एकं वस्तु दृष्ट्वा एकं वस्तु दृष्ट्वा अस्माभिः वस्तुवन्तरात्मना यदि तादात्म्यस्य संभावना क्रियते तर्हि वस्तुत्प्रेक्षा भवति। उदाहरणं किम् इति मया उक्तं। धूमस्तोमं तमश्शङ्के कोकी विरहशुष्मणाम् इति तत्सम्पन्नम् एवं किल। कोकी विरहशुष्मणां धूमस्तोमं तमश्शङ्के इति उक्तम्। एंड अस्याः एव अपरम् उदाहरणं। बालेन्दुवक्त्राण्यविकासभावात् बभुः पलाशान्यतिलोहितानि सद्यो वसन्तेन समागतानां नखक्षतानीव वनस्थलीनाम् इति वर्तते। एतदुक्तं वा न उक्तं वा? न उक्तम्। न उक्तं वा? पलाशकुसुमानां वक्रत्वलोहितत्वादि धर्मसम्बन्धेन सद्यः कृतनखक्षत तादात्म्य संभावनात् विषयस्य पलाशकुसुमानाम् उपादानाच्च उक्तविषया वस्तुत्प्रेक्षा इति उच्यते। अत्र बालेन्दुवक्त्राणि अविकासभावात् बभुः पलाशानि अतिलोहितानि सद्यो वसन्तेन समागतानां नखक्षतानीव वनस्थलीनाम् इति वर्तते। अभूद्वा अर्थज्ञानं सञ्जातं वा? इदानीं कानने वनमध्ये वनस्थलीनां नखक्षतानीव सद्यः वसन्तेन समागतानां वनस्थलीनां वसन्तेन नखक्षतानीव बभुः इति अन्वयः। अत्र किं भवति? वनस्थली नाम काचित् लता वर्तते। लता क्रीपर् ओके। क्रीपर् तत् पलाशलता। सा लता पलाशकुसुमस्य लता। सा that creeper belongs to पलाश फ्लवर ओके। पलाशपुष्पं कथं भवति? किञ्चित् वक्रं भवति, अनन्तरं रक्तवर्णं भवति पलाशपुष्पम्। एवं किञ्चित् वक्रं भवति। कथं भवति? अस्माकं नखं यथा वर्तते किल, नखः अत्र नखवत् किञ्चित् वक्रं भवति, परन्तु रक्तवर्णं भवति। किं? पलाशकुसुमानि कुत्र वर्तन्ते? लतायां भासन्ते। लतायां पलाशकुसुमानि भासन्ते। तत् कुतः तथा वर्तन्ते नाम पूर्णरूपेण पलाशकुसुमानां विकासः नैव सञ्जातः। पूर्णरूपेण पलाशकुसुमानां विकासः नैव सञ्जातः। यदि विकासः क्रियते इट नॉट ब्लूम्स, इट इज पूर्णरूपेण यदि भवति तर्हि तथा न भवति। अल्परूपेण पलाशकुसुमानां विकासः सञ्जातः,
अतः कथं भासते वक्रता वर्तते एवं पुनः रक्तवर्णयुक्तं भवति पलाशकुसुमं तत् कथं भासते इति बालेन्दुवक्राणि बालेन्दुः वर्तते किल शुक्लपक्षे इदानीं न पुनः शुक्लपक्षे यदा चन्द्रः आगच्छति आरम्भकाले कथं भवति पूर्णरूपेण न भासते वक्ररूपेण भासते चन्द्रः तद्वत् बालेन्दुवक्राणि कानि बालेन्दुवक्राणि पलाशकुसुमानि कथं भासन्ते बालेन्दुवक्राणि इव भासन्ते यथा बालेन्दुः वक्रं भवति तद्वदेव पलाशकुसुमपि किञ्चित् वक्रं भवति अतः बालेन्दुवक्राणि पलाशानि कथं वर्तन्ते अतिलोहितानि चन्द्रः पुनः श्वेतवर्णः भवति परन्तु पलाशकुसुमं कथं भवति रक्तवर्णम् अतिलोहितवर्णं भवति एतद् दृष्ट्वा किं क्रियते अत्र संभावना किं क्रियते उत्प्रेक्षा किं क्रियते इदानीं वसंत ऋतुः समागतः किं वसंत ऋतुः इदानीं समागतः वसंत ऋतुः इत्यस्य वसन्तः इति शब्दः पुल्लिङ्गे वर्तते अतः वसन्तः नाम कश्चित् कामुकः जातं वा कश्चित् पुरुषः कामुकः सः किं कृतवान् वसंत ऋतुः पलाशस्य वल्ली आसीत् किल लता आसीत् किल लतां पुनः सः किं कृतवान् लता इत्यस्य लता शब्दः स्त्रीलिङ्गे वर्तते अतः लता नाम काचित् स्त्री इत्यर्थः वसन्तः नाम कामुकः पुरुषः इत्यर्थः एवञ्च यदा वसन्तस्य आगमनं भवति यदा वसंत ऋतुः आगच्छति तदानीं सः वसन्तः किं कृतवान् लताख्य स्त्रीं परिगृह्य सः तस्यां पुनः नखेन क्षतं कृतवान् नखैः किं कृतवान् क्षतानि कृतवान् कुत्र कृतवान् स्त्रीणाम् उपरि अत्र स्त्री का लता एव स्त्री लताख्य स्त्रियां सः वसन्तः इत्याख्यः कामुकः पुरुषः स्त्रियाः देहस्य उपरि किं कृतवान् नखेन क्षतानि कृतवान् नखैः एवं गृहीतवान् अतः नखक्षतानि लतायां समुत्पन्नानि तदानीं किं भवति नखक्षतं यदा भवति तर्हि अन्तः रक्तं बहिरागच्छति एवञ्च एवं भवति एवं रूपेण चन्द्रस्य वक्रता यथा वर्तते तद्रूपेण रक्तवर्णयुक्तं वक्ररूपं तत्र दृश्यते ज्ञातं वा इदानीं यद्यपि किं वर्तन्ते अत्र वर्तते किं लता वर्तते पलाशलता वर्तते लतायां पुनः पलाशकुसुमानि समागतानि पलाशकुसुमानि दृष्ट्वा अयं कविः वर्णयति एतानि पलाशकुसुमानि इति नाहं मन्ये किन्तु इयं काचित् स्त्रियया मोहितः अयं वसन्ताख्यः कामुकः तस्याः उपरि आक्रमणं कृतवान् अतः तेन नखक्षतानि कृतानि तानि नखक्षतानि तत्र दृश्यन्ते अतिलोहितानि पलाशकुसुमानि तानि पलाशकुसुमत्वेन रूपेण नखक्षतानि दृश्यन्ते इति संभावना क्रियते न निश्चयरूपेण वदति तदेव उच्यते बालेन्दुवक्राण्यविकासभावात्
पलाशानि अतिलोहितानि बभुः बभौ बभुतुः बभुः सद्यो वसन्तेन समागतानां वनस्थलीनां नखक्षतानीव बभुः इत्यर्थः। तेन अत्र वस्तुप्रेक्षा वर्तते। वस्तु विषयः कः? पलाशकुसुमाः, पलाशकुसुमानि। विषयस्य अत्र स्वीकरणं वर्तते, उपादानं वर्तते, विषयस्य उल्लेखः अत्र कृतः वर्तते। एवञ्च विषयस्य उल्लेखात् उक्तविषया वस्तुत्प्रेक्षा। वस्तु किम् अत्र, किं वस्तु अत्र? पलाशकुसुममेव वस्तु। तत् अत्र उक्तम् अस्ति शब्देन। पलाशानि अतिलोहितानि पलाशानि इति शब्देन विषयस्य उपमेयस्य कथनं वर्तते। अतः उक्तविषया वस्तुत्प्रेक्षा इति अत्र समन्वयः कर्तुं शक्यते। बालेन्दुवक्त्राण्यविकासभावात् बभुः पलाशान्यतिलोहितानि सद्यो वसन्तेन समागतानां नखक्षतानीव वनस्थलीनाम्। पठतु। बालेन्दुवक्त्राण्यविकासभावात् बभुः पलाशान्यतिलोहितानि सद्यो वसन्तेन समागतानां नखक्षतानीव वनस्थलीनाम्। हरे नमः। बीवीजी नास्ति वा अत्र? अस्ति अस्ति अस्ति। अहमस्मि अत्र एव। यस् यस्। सर्वं श्रुतं वा? श्रुतं, सर्वं श्रुतं। समीचीनम्। सर्वं श्रुतम्। ओके अति समीचीनं। समीचीनम्। अतः अत्र सम्भावना क्रियते एवं। तावदेव। अत्र विषयस्य उक्तत्वात् अर्थात् उपमेयस्य कथनात् शब्देन अत्र लिम्पदीवतमोऽङ्गानि वर्षदीवाञ्जनं नवः इति अन्यदुदाहरणं वर्तते। तत्र पुनः विषयस्य उल्लेखः न क्रियते। अतः तत्र अनुक्तविषया वस्तुत्प्रेक्षा इति उच्यते। हरये नमः। पुनः ब्रूमः किञ्चित् इंटरनेट् प्राब्लम्।